श्रीमीनाक्षी पंचरत्नम् उद्यद्भानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां उद्यद्भानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्टीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां बिम्बोष्टीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणदोऽस्मि सन्ततमहं कारुण्यवारां निधिं मीनाक्षीं प्रणदोऽस्मि सन्ततमहं कारुण्यवारां निधिं श्रीमीनाक्षी पञ्चरत्नम् उद्यद्भानुसहस्रकोटिसदृशां केयूरहारोज्ज्वलां बिम्बोष्टीं स्मितदन्तपङ्क्तिरुचिरां पीताम्बरालङ्कृतां विष्णुब्रह्मसुरेन्द्रसेवितपदां तत्त्वस्वरूपां शिवां मीनाक्षीं प्रणदोऽस्मि सन्ततमहम् कारुण्यवारां निधिं मुक्ताहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां मुक्ताहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जिन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां शिञ्जिन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणदोऽस्मि सन्ततमहम् कारुण्यवारां निधिं मीनाक्षीं प्रणदोऽस्मि सन्ततमहं कारुण्यवारां निधिं मुक्ताहारलसत्किरीटरुचिरां पूर्णेन्दुवक्त्रप्रभां शिञ्जिन्नूपुरकिङ्किणीमणिधरां पद्मप्रभाभासुरां सर्वाभीष्टफलप्रदां गिरिसुतां वाणीरमासेवितां मीनाक्षीं प्रणदोऽस्मि सन्ततमहं कारुण्यवारां निधिं श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्राङ्कितबिन्दुमध्यवसतीं श्रीमत्सभानायकीं श्रीचक्राङ्कितबिन्दुमध्यवसतीं श्रीमत्सभानायकीं श्रीमच्छण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं श्रीमच्छण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणदोऽस्मि सन्ततमहं कारुण्यवारां निधिं मीनाक्षीं प्रणदोऽस्मि सन्ततमहं कारुण्यवारां निधिं श्रीविद्यां शिववामभागनिलयां ह्रीङ्कारमन्त्रोज्ज्वलां श्रीचक्राङ्कितबिन्दुमध्यवसतीं श्रीमत्सभानायकीं श्रीमच्छण्मुखविघ्नराजजननीं श्रीमज्जगन्मोहिनीं मीनाक्षीं प्रणदोऽस्मि सन्ततमहं कारुण्यवारां निधिं श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां
श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणा वेणुमृदङ्गवाद्यरसिकां नानाविधाडम्बरां वीणा वेणुमृदङ्गवाद्यरसिकां नानाविधाडम्बरां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिं श्रीमत्सुन्दरनायिकां भयहरां ज्ञानप्रदां निर्मलां श्यामाभां कमलासनार्चितपदां नारायणस्यानुजां वीणा वेणुमृदङ्गवाद्यरसिकां नानाविधाडम्बरां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारान्निधिं नानायोगिमुनीन्द्रहृन्निवसतीं नानार्थसिद्धिप्रदां नानायोगिमुनीन्द्रहृन्निवसतीं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलां नारायणेनार्चितां नानापुष्पविराजिताङ्घ्रियुगलां नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं नानायोगिमुनीन्द्रहृन्निवसतीं नानार्थसिद्धिप्रदां नानापुष्पविराजिताङ्घ्रियुगलां नारायणेनार्चितां नादब्रह्ममयीं परात्परतरां नानार्थतत्त्वात्मिकां मीनाक्षीं प्रणतोऽस्मि सन्ततमहं कारुण्यवारां निधिं इति श्री मीनाक्षी पञ्चरत्नं सम्पूर्णम् इति श्री मीनाक्षी पञ्चरत्नं सम्पूर्णम्।